ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हौं जूं सः ॐ भूर्भुवस्वः
ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे
जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं सुगन्धिं पुष्टिवर्धनम् अराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातवेदसे सुनवाम सोमं तत्सवितु वरेण्यं
सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों ॐ हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों हों जूं सः ॐ भूर्भुवस्वः ॐ त्र्यम्बकं यजामहे जातु वेदसे सुनवाम सोमं तत्सवितुर्वरेण्यं सुगन्धिं पुष्टिवर्धनं हराति यतो निदहाति वेद भर्गो देवस्य धीमहि उर्वारुकमिव बन्धनान् सन्नपर्षदति दुर्गाणि विश्वा धियो यो नः प्रचोदयात् मृत्युर्मुक्षीयमामृतात् नानेव सिन्धु दुरिताद्यग्निः ॐ सः जूं हों